नमस्ते। डिग्री प्रथम वर्षं द्वितीय सेमिस्टरः पाठस्य नाम वैज्ञानिक बृहत् संहिता आचार्य पुल्ल श्रीरामचंद्रुडु प्रायोजकः डॉक्टर म्यान राघव राजेंद्र प्रसादः संस्कृत भाषा आचार्यः फोन पे नंबर 9884 कवि परिचयः कवि परिचयः वैज्ञानिक बृहत् संहिता आचार्य पुल्ल श्रीरामचंद्रुडु वैज्ञानिक बृहत् संहिता इत्ययं पाठ्यभागः महामहोपाध्याय बिरुदांचितेन आचार्य पुल्ल श्रीरामचंद्रुडु महाभागेन रचितात् वैज्ञानिक षाण्मुखम् इति ग्रन्थात् गृहीतः। अयं महानुभावः 1927 तमे वर्षे अक्टोबर मासस्य 23तमे दिनाङ्के 23 अक्टोबर 1927 आन्ध्रप्रदेशस्थ पूर्वगोदावरी मण्डलान्तर्गते इन्दुपुरं नामके ग्रामे अजायत। अस्य पितरौ पुण्यदम्पती सत्यवती सत्यनारायण शास्त्रिनौ। श्रीरामचंद्र महोदयः बाल्ये स्वपितुः सकाशे संस्कृत भाषां तेलुगु भाषां ततश्च संस्कृत व्याकरण शास्त्रं प्रसिद्धानि कालिदासादीनां काव्यानि च अधीतवान्। अयं स्वचतुर्दशे वयस्येव सौभाग्यवतीं सुब्बलक्ष्मीं पर्यनयत्। तदनन्तरं चेन्नै नगरं गत्वा तत्रस्थ सर्वकारस्य संस्कृत महाविद्यालये विद्याम् अभ्यस्य वेदांत शिरोमणि परीक्षायां सर्वप्रथमताम् अलभत। 1948 तमे वर्षे अध्यापकवृत्तौ प्रविष्टोऽयं सुधीः न्याय व्याकरण अद्वैत वेदांत साहित्यादि शास्त्राणि प्रसिद्धेभ्यः गुरुभ्यः अधीत्य महत्कौशलम् अध्यगच्छत्। स्वगुरुभ्यः आलंकारिक चक्रवर्तीत्वमिति प्रशंसां प्राप्तवान् अयं तपस्वी आचार्यः। संस्कृत साहित्य शास्त्रे प्रसिद्धानां सर्वेषां ग्रन्थानां कृते बालानन्दिनी व्याख्यां तेलुगु भाषया विरचयत्। अपि च अलङ्कारशास्त्रस्य इतिहासः इति ग्रन्थमपि अलिखत्। 1960 तमे वर्षे उस्मानिया विश्वविद्यालयस्य संस्कृत विभागे प्रवाचकपदं प्राप्य 1987 तमवर्षपर्यन्तम् अधीति बोधाचरण प्रचारैः संस्कृत मातरम् असेवत। अयम् आचार्यवर्यः अधीति बोधाचरण प्रचारैः संस्कृत मातरम् असेवत। अयम् आचार्यवर्यः। तदनन्तरमपि निरन्तराध्ययन अध्यापन तत्परः अयं विद्वन्मूर्धन्यः व्याकरण वेदांत साहित्यादि शास्त्रेषु लौकिक साहित्येपि प्रायः 200 ग्रन्थान् अरचयत्। अत्र स्वयं रचितानि काव्यानि निबन्धग्रन्थाः व्याख्यानानि च वर्तन्ते। श्रीमद् वाल्मीकि रामायणस्य सम्पूर्णस्य तेलुगु भाषायां प्रतिपदार्थ तात्पर्यैः सह व्याख्याम् अरचयत् अयम्। अपरः वाग्विदाम्बरः प्राचीन संप्रदायम् अनुसृत्य आधुनिक कालानुगुणं कौण्डिन्यस्मृतिः इति ग्रन्थम् अरचयत्। अपि च भरतमुनेः नाट्यशास्त्रं महाभारत सारसंग्रहः पाश्चात्य तत्त्वशास्त्रस्य इतिहासः हिन्दूमतं श्रीमद्भगवद्गीता इत्यादयः नैके प्रसिद्धाः ग्रन्थाः वर्तन्ते अस्य महोदयस्य रचनासु। वेदांत विशारद विश्वभारती कालिदास ज्ञानरत्न महामहोपाध्याय वाचस्पति प्रतिभामूर्तिः इत्यादिभिः बहुभिः बिरुदैः सम्मानितः अयं विपश्चित् भारत सर्वकारस्य राष्ट्रपति पुरस्कारेणापि सत्कृतः। अपि च 2011 तमे वर्षे भारत सर्वकारः
संस्कृतवाङ्मयकोविदम् एनं पद्मश्रीबिरुदेन समभ्यर्चयत। गीताञ्जलिः सुसंहतभारतम् इत्याभ्यां रचनाभ्याम् उत्तरप्रदेशसर्वकारात् विशेषसम्माननं प्राप्तवान्। एवं श्री पुलल श्रीरामचन्द्रो महाभागस्य जीवनसरणिः विचार्यते चेत् अयं महान् कविः, विमर्शकः, शास्त्रज्ञः, निबन्धकः, वैयाकरणः, आलङ्कारिकः, व्याख्याकारः, स्मृतिकारः, अनुवादकः, उत्तमोत्तमः अध्यापकः इति ज्ञायते। निरन्तरं गीर्वाणी सेवातत्परोऽयम् आचार्य श्रीरामचन्द्रो महाभागः 2015तमे वर्षे जून् मासस्य 24 दिनाङ्के दिवङ्गतः। पाठ्यभागस्य परिचयः। वैज्ञानिकबृहत्संहिता इत्ययं पाठ्यभागः श्रीरामचन्द्रमहाभागेन रचितात् वैज्ञानिकषाण्मुखम् इति ग्रन्थात् गृहीतः। ग्रन्थे अस्मिन् पाणिनिः, कणादः, कौटिल्यः, आर्यभट्टः, वराहमिहिरः, भास्कराचार्यः इति षण्णां वैज्ञानिकशास्त्रप्रणेतॄणां प्राचीन आचार्याणां परिचयं कृतवान् आचार्यः रामचन्द्र महोदयः। न केवलं सामान्यः परिचयः, अपि तु एतेषां शास्त्रज्ञानां शास्त्राणि कृस्त्रम् अवलोक्य तत्तत् शास्त्रस्य वैज्ञानिकविवेचनं, तत्सिद्धान्तानां प्रासङ्गिकतां च अत्र सः समुपस्थापितवान्। एतेषु भाषाशास्त्रकाराः लिङ्ग्विस्टिक्, परमाणुवादाः एटोनमिक् थियरी, तत्त्वज्ञाः, गणितशास्त्रज्ञाः मैथमेटिशियन्स्, ज्योतिषशास्त्रज्ञाः एस्ट्रोलजर्स्, खगोलशास्त्रज्ञाः एस्ट्रोनमर्स्, अर्थशास्त्रज्ञाः एकोनमिस्ट्स्, मेकर्स् ऑफ स्टेट क्राफ्ट वर्तन्ते। वराहमिहिरः तु संस्कृतवाङ्मये अत्यन्तं प्रसिद्धः। अयं पण्डितः पञ्चसिद्धान्तिका, बृहत्संहिता, बृहज्जातकम् इति त्रीणि ग्रन्थान् अरचयत्। ते त्रयः अत्यन्तम् अद्यावधि अपि विश्वे सर्वत्र प्रामाणिकाः ग्रन्थाः। पञ्चसिद्धान्तिका ग्रन्थे भारते बहुकालात् लब्धप्रचाराणां पैतामह, वासिष्ठ, रोमक, पौलिश, सौरसिद्धान्तानां सारः निक्षिप्तः। बृहज्जातकम् इति वराहमिहिरस्य द्वितीयः ग्रन्थः, फलभागसम्बद्धः 20 अध्यायात्मकः ग्रन्थः। अस्यैव होराशास्त्रमिति अन्यत् नाम प्रसिद्धम् अस्ति। बृहत्संहिता तु ज्योतिष, खगोल, भूगोल सम्बद्धानां नैकेषां वैज्ञानिकविषयाणां विवरणात्मको ग्रन्थः अस्ति। वराहमिहिरः उज्जयिनी निकटवासिनः आदित्यदास आख्यस्य पुत्रः आसीत्। अयं पञ्चमशताब्द्याः अन्ते जातः इति अस्य ग्रन्थेभ्यः अवगम्यते। अनेन सर्वाः विद्याः विशेषतः च ज्योतिषशास्त्रं पितृसकाशादेव अधीतम्। अयं क्रीस्तुशकस्य 587 तमे वर्षे मृतः इति वदन्ति परिशीलकाः। पाठ्यभागः ज्योतिषशास्त्रीयशाखाः सर्वाः अपि मेलयित्वा तद्गतानां विषयाणां सर्वेषाम् अपि चर्चा यस्मिन् क्रियते तस्य ग्रन्थस्य नाम पुरा संहिता इति आसीत्। बृहत्संहितायां 105 अध्यायाः सन्ति। प्रायः 400 श्लोकेषु विरचितः अयं ग्रन्थः। सूर्यचन्द्रादि ग्रहाणां सञ्चारः, नक्षत्रमण्डले तेषां सञ्चारेण भुवि वसतां प्राणिनां शुभाशुभफलानि, भारतवर्षस्य 9 विभागाः, मेघानां गर्भधारणं, वृष्टिश्च, मार्गशीर्षादि मासेषु धृतगर्भाणां मेघानां वर्षणरीतयः, आकस्मिकी वृष्टिः, भूकम्पः, उल्कापातः, इन्द्रधनुः, गृहनिर्माणपद्धतिः, भूम्यन्तर्गत जलसम्बद्धाः विषयाः, वृक्षायुर्वेदः इत्यादि बहून् विषयान् ग्रन्थे अस्मिन् वराहमिहिरः सुस्पष्टं व्यवृणोत्। अद्य विस्मृतप्रायाः अनेके विषयाः
वराहमिहिरेण बृहत्संहितायां प्रतिपादिताः इति उपरि दत्तया विषयसूचिकया स्पष्टम् अवगम्यते। केचित् विषयाः आधुनिकवैज्ञानिकसम्मताः, केचित्तु आधुनिकवैज्ञानिकज्ञानम् अपि अतीत्य वर्तन्ते। चन्द्रग्रहणसूर्यग्रहणे राहोः वा केतोः वा न भवतः, किन्तु भुवः छायया चन्द्रोपरागः, चन्द्रस्य छायायाः प्रसरणेन सूर्योपरागः च भवति इति दिव्यदृष्टीनां पूर्वऋषीणां मतं। वराहमिहिरः युक्तिप्रदर्शनपूर्वकं बृहत्संहितायां व्यवृणोत्। श्लोकः। भूच्छायां स्वग्रहणे भास्करमर्कग्रहे प्रविशतीन्दुः, प्रग्रहणमतः पश्चान्नेन्दोः भानुश्च पूर्वार्धात्, चन्द्रोदः स्थगयति रविमम्बुदवत् समागतः पश्चात्, प्रतिदेशमतश्चित्रं दृष्टिवशात् भास्करग्रहणम्। श्लोकः। भूच्छायां स्वग्रहणे भास्करम् अर्कग्रहे प्रविशति इन्दुः, प्रग्रहणम् अतः पश्चात् इन्दोः भानोः च पूर्वार्धं, चन्द्रः अधः स्थगयति रविम् अम्बुदवत् समागतः पश्चात्, प्रतिदेशम् अतश्चित्रं दृष्टिवशात् भास्करग्रहणम्। न इदं मत् उपज्ञं पूर्वाचार्यैः एव प्रतिपादितम् इति भनति वराहमिहिरः। तस्मिन् काले प्रथितं नगरग्रामादिनिर्माणं, गृहप्रासादादिनिर्माणं, तत्र अनुसर्तव्याः अंशाः अपि बृहत्संहितायाम् उपवर्णिताः। अपि च वास्तुसम्बन्धिनः अन्ये विषयाः, प्रतिमानिर्मितिशिल्पकलादयः च अत्र उट्टङ्किताः। स्त्रीणां वैशिष्ट्यं, तासां पवित्रतां च वर्णयेता वराहमिहिरेण 20 श्लोकैः स्त्रीप्रशंसा अध्यायः नाम कश्चित् अध्यायः एव पृथक् निर्मितः। सर्वेषामपि प्राणिनाम् अन्नात् अपि गरीयः जलं प्राणधारणे। भूमेः अन्तः कीदृशेषु स्थानेषु कियति दूरे जलं लभ्येत इति दकारगल अध्याये 125 श्लोकैः सुविस्तृतं प्रतिपादितं वराहमिहिरेण। मानवस्य शरीरे यथा रक्तनाड्यः भवन्ति, यथा च तासु रक्तं प्रवहति, तथैव भूमेरन्तरपि भूमेः अन्तः अपि जलनाड्यः सन्ति, तासु च जलं प्रवहति। उपरि स्थितानां तत्तत् वृक्षगुल्मादीनां साहाय्येन जलं भूमेः अन्तः कुत्र अस्ति इति ज्ञातुं शक्यते इति अस्य अध्यायस्य सारः। एतादृशैः चिह्नैः किल केचित् अद्यापि जलं भूमेः अन्तः स्थितं जानन्ति। वृक्षायुर्वेद अध्याये कृषिसम्बद्धाः नैके विषयाः प्रतिपादिताः। भुवं कृष्ट्वा कथं सा बीज आवापाय सन्नद्धीकर्तव्या, बीजानां शुद्धिः कथं कार्या, कीदृशं दोहदादिकं कर्तव्यं, वृक्षकानां परस्परं कियति दूरे रोपणं कर्तव्यम् इत्यादयः विषयाः अस्मिन् अध्याये चर्चिताः। एवं वराहमिहिरेण न केवलं खगोल, गणित, होरादिसम्बद्धाः एव दैनन्दिनव्यवहार उपयोगिनः अनेके अविदितचराः विषयाः अपि वर्णिताः। पश्चात्तनैः पूर्वजैः विद्वद्भिः विषयाणाम् एतेषाम् उपेक्षा एव कृता। अतः अविच्छिन्नस्य विमर्शस्य अभावात् सर्वम् अपि इदं तत्रैव स्थितं यत्र वराहमिहिरेण समापितम्। यदि अविच्छिन्नः विमर्शः अभविष्यत् बहुकालात् पूर्वमेव भारतीयाः पाश्चात्यैः मनसा अपि अचिन्तनीयां वैज्ञानिकीं प्रगतिम् अलप्स्यन्त। ज्योतिषशास्त्रं महासमुद्रं बुद्धिमन्दरेण मथित्वा मया अयं शास्त्रचन्द्रः समुद्धृतः।
ग्रन्थस्य अस्य एकस्मात् स्थानात् स्थानान्तरं प्रति गमने वा मुखात् मुखे सञ्चरणे वा लेखकप्रमादेन वा केचित् दोषाः सम्भाव्यन्ते अथवा मयैव केचित् दोषाः अज्ञानेन कृताः भवेयुः तान् अपहाय विद्वांसः ग्रन्थम् एतं गृह्णीयुः इति सविनयविशेषं वदति वराहमिहिरः। ज्योतिषशास्त्रसमुद्रं प्रमथ्य मतिमन्दराद्रिनाथमया लोकस्य आलोककरः शास्त्रशशाङ्कः उत्क्षिप्तः समुक्षिप्तः ज्योतिषशास्त्रसमुद्रं प्रमथ्य मतिमन्दर अद्रिनाथ मया लोकस्य आलोककरः शास्त्रशशाङ्कः समुक्षिप्तः ग्रन्थस्य यत् प्रचरतो अस्य विनाशमेति लेख्यात् बहुश्रुतमुखा अधिगमक्रमेण यद्वा मया कुकृतम् अल्पम् इहा कृतं वा कार्यं तदत्र विदुषा परिहत्य रागम्। ग्रन्थस्य यत् प्रचरतो अस्य विनाशमेति लेख्यात् बहुश्रुतमुख अधिगमक्रमेण यद्वा मया कुकृतम् अल्पमिहाकृतं वा कार्यं तदत्र विदुषा परिहत्य रागम्। निबन्धप्रश्नाः। एकं संस्कृतवाङ्मये वराहमिहिरस्य वैशिष्ट्यं विवृणुत। द्वितीयं बृहत्संहितायाः महत्त्वं निरूपयत। तृतीयः प्रश्नः वराहमिहिरेण बृहत्संहितायां वर्णितान् अंशान् विवृणुत। चतुर्थः वैज्ञानिकशास्त्रप्रणेतृषु वराहमिहिरस्य वैदुष्यं स्वपाठ्यक्रमम् अनुसृत्य विवृणुत। पंचमः वैज्ञानिकषाण्मुखं ग्रन्थे लिखितानुसारं षण्णां वैज्ञानिकानां परिचयं कृत्वा तेषु वराहमिहिरस्य वैशिष्ट्यं स्पष्टीकुरुत। सन्दर्भवाक्यानि। एकं प्रग्रहणमतः पश्चान्नेन्दोः भानोश्च पूर्वार्धात्। प्रग्रहणम् अतः पश्चात् इन्दोः भानोः च पूर्वार्धात्। द्वितीयः प्रतिदेशमतश्चित्रं दृष्टिवशात् भास्करग्रहणं। प्रतिदेशम् अतश्चित्रं दृष्टिवशात् भास्करग्रहणं। तृतीयः मानवस्य शरीरे यथा रक्तनाड्यः भवन्ति यथा च तासु रक्तं प्रवहति तथैव भूमेरन्तरपि भूमेः अन्तः अपि जलनाड्यः सन्ति तासु जलं प्रवहति। ज्योतिषशास्त्रमहासमुद्रं बुद्धिमन्दरेण मथित्वा मया अयं शास्त्रचन्द्रः समुद्धृतः। पंचमः यद्वा मया कुकृतम् अल्पमिहाकृतं वा कार्यं तदत्र विदुषा परिहृत्य रागम्। यद्वा मया कुकृतम् अल्पम् इह आकृतं वा कार्यं तदत्र विदुषा परिहृत्य रागम्। धन्यवादः। नमस्ते।